సబభ్యా సదస్మే స్వరుస్థాలముదకపురణం ఉదకపురణే వరుణాయ నమః। స్వరుస్థల్య ప్రక్షాళిత తण्डुलादि ప్రక్షిపణ वसुद्धत्रायस्य सुदत्ते मैनंग हिंसे दिवानमले मालकेरन्तरिक्षं माहिंस प्रदीप्य संभवाः स्वरुस्थाल्य तण्डुलादि प्रक्षिपणं प्रक्षिपणं प्रजापतये नमः। आज्य व्यक्षण ओं घृतेन सिद्धमधुन्न समजत्तकविश्वदेवरनुमदावरद्भेः वरज सप्तेः पयस्य पिदम्बनस्मात् सितेः पयस्साभङ्गभृत्तस्व। आज्यवेक्षणे वसुभ्यो नमः। सर्वेक्षणं ओं अनमदिनस्य नोदेयन विभस्याः सुस्मिन्नाः प्रवक्तातारन्तरिक्ष भर्जन्नो देहि दिपदे चतुष्पदे। सर्वेक्षणं सर्वेक्षणे प्रजापतये नमः। पर्याग्निकरणं परित्वग्ने पुरकवय्यं विप्रं सहस्रधीमहि ध्रुवसदरं हवे दिवे हंतारकभन्दरावत्तं। हरे ओम। दग्धकार्तिकशानलभ्य उत्तरंग भ्रमणं पर्याग्निकरणे ममरद्भ्यो नमः। हरे ओम। श्रुतसुच मण्डलं सुखी गुरुस्वामी समन्त्रेण ओम ब्रह्मा वेदौनि हितो सासु वेद विभुर विष्णु भवे सुत्तरे मल्लार कुतन वेत सिद्ध पद भजे पुण्यग्ने हरे मंडलक सुजोरि दोयं यं ब्रह्मस्य भवरसमनि भवो वरुण चोदक वृन्दपतिरमन्नो शुभ सुच पवित्रीकरणं धूपदीपेन गन्धपुष्पेन ओम ब्रह्मा वेदौनि हितो सासु वेद विभुर विष्णु भवे सुत्तरे मल्लार कुतन वेतो सितो पद भजे पुण्यं अग्निहोते नेहि शोचपर्यां भव। हरि ओं। श्रुक्श्रुव प्रतपनं ओं प्रतिष्ठ रक्ष रक्ष प्रतिष्ठ अदारत्तय निस्तप्त रक्ष निस्तप्त अरत्तय अनिसिते शिष्यपत्त गुच्छ बाजनिकत्वा बाजद्धाय समारधि। श्रुक्श्रुव प्रतपनं श्रुक्श्रुव प्रतपने ओं अग्नये नमः। श्रुक्श्रुव समार्जनं ओं सरस्वती जन्यङ्गर्भमन्तरङ्ग सिद्ध्याः पङ्क्ति सुकृत्तक विभर्ति अपाकुरसेन वरुणन्न संवेद्रं श्रीये जुनयन्माः पशुराजा कुशिरमूलदारभ्य श्रुक्श्रुवायो समार्जनं श्रुक्श्रुव समार्जने ओं इन्द्राय नमः। श्रुक्श्रुव अभीक्षणम् ओं वरुणस्य दम्बनमसि वरुणस्य सम्बसर्जनिस्ता वरुणस्य रुदहदन्यसि वरुणस्य रुदहदनमसि वरुणस्य रुदहदनवासिद्धा। श्रुक्श्रुवय्य प्रणितदकेन भक्षणं श्रुक्श्रुव भक्षणं वरुणाय नमः। श्रुक्श्रुव पुनः प्रतपनम् ओं इदं न ब्रह्मचक्रं जम्भे प्रियमस्मत्मस्मत्तान् वायुदेव ददत्त श्रीयतमनदसिद्ध स्वाहा। चरुदासनं मोग्नय गायत्राय त्रिवृत्ते रतन्तराय कपाल इन्द्राय दष्टभाय पंचदशाय बाहत्ताय एकादश कपाल विश्वभ्य ददभ्य जागतभ्य सप्तादशभ्य वैहतभ्य द्वादश कपाल मित्रवरुणाभ्य मनुष्ठभाभ्यं एकविंशाभ्यं वैराज्याभ्यं पयस्य बृहस्पतिः पङ्काय त्रीणं वायस्य त्रीणं वराय तारोः तारोः समुद्रो उष्णहाय त्रयत्रिंशाय रवित्ताय द्वादश कपालपञ्चपत्तश्चरोः रदित्तविष्णपत्ने दरुभग्नाय वैश्वकराय द्वादश कपालः निबद्धोऽष्टकपालः चरुर्धासने ॐ स्कन्दाय नमः। आज्यद्वमनं ॐ अयज्ञपुष्टिरक्रविद्या सदन मातरान् पुरा पितरप्त प्रियञ्चो आज्यद्वमने ॐ चन्द्रमसे नमः। शरु ऋत्ववनं ॐ वसन्तत्रायस्य सदित्तमैनग हिंसदिव्यं बालखिलन्तरिक्षणवा हिंस प्रतिव्य संभव शरुऋत्ववने ॐ पुण्डरीकाख्याय नमः। आज्या बलवनं। कुलायन्यकृतपते पुरं दिशन्नाः सिदसदन्न पृथिव्याः पवित्ररुद्रवसन्नो गुणं कृपा ब्रह्म पिपीयाः सौभग्नायाः सनसर्जाः साधयत्तवयत्ताः अज्जबलकनैदिगभ्यो दिग्भ्यो नमः। हरिः ओम्। अज्यस्तल्य श्रुतनियजनम् ओम हविष्मन्तिमापोः विस्मा आदिवसक्ति हविष्मानदेभ्यो धूरो हविष्मा अज्यस्तालं श्रुवनियजनं श्रुवनियजनं सूर्याय नमः। उत्पवनकमुतलनं ओम देव सत्याः सवित प्रसभिश्चुनवाहुप्य पृष्णहस्ताभ्यं उत्पवनमुतलने ओम चन्द्रमसे नमः।